जय श्रीमन्नारायण। जय श्रीमन्नारायण। ओम मातृदेवो भव। ओम मातृदेवो भव। ओम पितृदेवो भव। ओम पितृदेवो भव। ओम आचार्यदेवो भव। ओम आचार्यदेवो भव। ओम श्रीकृष्ण परब्रह्मणे नमः। ओम श्रीकृष्ण परब्रह्मणे नमः। अथ श्रीमद्भगवद्गीता अथ श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। पञ्चदशोऽध्यायः। पुरुषोत्तमप्राप्तियोगः। पुरुषोत्तमप्राप्तियोगः। श्रीभगवानुवाच श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् ऊर्ध्वमूलमधः शाखम् अश्वत्थम् अश्वत्थम् प्राहुरव्ययम् प्राहुरव्ययम् छन्दांसि छन्दांसि यस्य पर्णानि यस्य पर्णानि यस्तं वेद यस्तं वेद स वेदवित्। स वेदवित्। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वम् अधश्चोर्ध्वम् प्रसृताः प्रसृताः तस्य शाखाः तस्य शाखाः गुणप्रवृद्धा गुणप्रवृद्धा विषयप्रवालाः विषयप्रवालाः अधश्च मूलानि अधश्च मूलानि अनुसन्ततानि अनुसन्ततानि कर्मानुबन्धीनि कर्मानुबन्धीनि मनुष्यलोके। मनुष्यलोके अधश्चोर्ध्वं प्रसृताः तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह न रूपमस्येह तथोपलभ्यते तथोपलभ्यते नान्तो न चादिः नान्तो न चादिः न च सम्प्रतिष्ठा न च सम्प्रतिष्ठा अश्वत्थमेनम् अश्वत्थमेनं सुविरूढमूलम् सुविरूढमूलम् असङ्गशस्त्रेण असङ्गशस्त्रेण दृढेन छित्त्वा दृढेन चित्वा न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदम् ततः पदं तत्परिमार्गितव्यम् तत्परिमार्गितव्यं यस्मिन् यस्मिन् गता गता न निवर्तन्ते
निवर्तन्ति भूयः न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहा जितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैः विमुक्ताः सुखदुःखसङ्गैः गच्छन्त्यमूढाः पदमव्ययं तत् निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चापि उत्क्रामति ईश्वरः गृहीत्वा एतानि संयाति वायुर्गन्धा निवासयात् शरीरं यदवाप्नोति यच्चापि उत्क्रामतीश्वरः
गृहीत्वा एतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रं श्रोत्रं चक्षुः चक्षुः स्पर्शनं च स्पर्शनं च रसनं रसनं घ्राणमेव च घ्राणमेव च अधिष्ठाय अधिष्ठाय मनश्चायं मनश्चायं विषयान् विषयान् उपसेवते उपसेवते श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयान् उपसेवते उत्क्रामन्तं क्रामन्तं स्थितं वापि स्थितं वापि भुञ्जानं वा भुञ्जानं वा गुणान्वितं गुणान्वितं विमूढा विमूढा नानुपश्यन्ति नानुपश्यन्ति पश्यन्ति पश्यन्ति ज्ञानचक्षुषः ज्ञानचक्षुषः उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो यतन्तो योगिनश्चैनं योगिनश्चैनं पश्यन्ति पश्यन्ति आत्मनि आत्मनि अवस्थितम् अवस्थितं यतन्तोऽपि यतन्तोऽपि अकृतात्मानः अकृतात्मानः नैनं पश्यन्ति नैनं पश्यन्ति अचेतसः अचेतसः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्य यदादित्या गतं तेजः गतं तेजः जगद्भासयते जगद्भासयते अखिलम् अखिलं यच्चन्द्रमसि यच्चन्द्रमसि यच्चाग्नौ यच्चाग्नौ तत्तेजो तेजो विद्धि मामकम् विद्धि मामकम् यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च कामाविश्य च भूतानि भूतानि धारयामि धारयामि अहम् अहं वोजसा ओजसा पुष्णामि च पुष्णामि च औषधीः सर्वाः औषधी सर्वाः सोमो भूत्वा सोमो भूत्वा रसात्मकः रसात्मकः
गामाविश्य च भूतानि धारयामि अहमोजसा पुष्णामि च औषधीः सर्वाः सोमो भूत्वा रसात्मकः अहम् अहं वैश्वानरो वैश्वानरो भूत्वा भूत्वा प्राणिनां देहमाश्रितः देहमाश्रितः प्राणापान प्राणापाना समायुक्तः समायुक्तः पचाम्यन्नं पचाम्यन्नं चतुर्विधम् चतुर्विधम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिः ज्ञानम् अपोहनं च वेदैश्च सर्वैः अहमेव वेद्यः वेदान्तकृत् वेदविदेव च अहम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैः अहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्च अक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थः अक्षर उच्यते द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेति उदाहृतः यो लोकत्रयम् आविश्य बिभर्ति अव्यय ईश्वरः उत्तमः पुरुषस्त्वन्यः परमात्मेति उदाहृतः यो लोकत्रयमाविश्य बिभर्ति अव्यय ईश्वरः
यस्माक्षरम् यस्माक्षरम् अतीतोऽहम् अतीतोऽहम् अक्षरादपि च अक्षरादपि च उत्तमः उत्तमः अतोऽस्मि लोके अतोऽस्मि लोके वेदे च वेदे च प्रथितः प्रदितः पुरुषोत्तमः पुरुषोत्तमः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवम् यो मामेवम् असम्मूढः असम्मूढः जानाति जानाति पुरुषोत्तमम् पुरुषोत्तमम् स सर्ववित् स सर्ववित् भजति माम् भजति माम् सर्वभावेन भारत सर्वभावेन भारत यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमम् इति गुह्यतमम् शास्त्रम् शास्त्रम् इदमुक्तम् इदमुक्तम् मया नघ मया नघ एतद्बुद्ध्वा एतद्बुद्ध्वा बुद्धिमान् स्यात् बुद्धिमान् स्यात् कृतकृत्यश्च कृतकृत्यश्च भारत भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति श्रीमद्भगवद्गीतासु इति श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमप्राप्ति पुरुषोत्तमप्राप्ति योगो नाम योगो नाम पञ्चदशोऽध्यायः पञ्चदशोऽध्यायः ॐ मातृदेवो भव ॐ मातृदेवो भव ॐ पितृदेवो भव ॐ पितृदेवो भव ॐ आचार्यदेवो भव ॐ आचार्यदेवो भव ॐ श्रीकृष्णपरब्रह्मणे नमः ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमन्नारायण श्रीमन्नारायण
करिष्ये वचनं तव करिष्ये वचनं तव सर्वं श्रीकृष्णार्पणमस्तु सर्वं श्रीकृष्णार्पणमस्तु जय श्रीमन्नारायण जय श्रीमन्नारायण శ్రీమన్నారాయణ